34வது தசகம் ஸ்ரீராமச்சரித்தம் சாந்திரானந்த ராகம். கீர்வாணைரத்யமானோ தசமுகநிதனம் கோசலேஸ்வஸ்ய புத்ரீயாமிஷ்டிமிஷ்ட்வா தஷு ததுஷி தசரதா क्षमाभृते पाह्यसात्यं तद्भुक्त्या तत्पुरन्ध्रीष्वपि दिसृषो समं जातगर्भासु जातो रामस्त्वं लक्ष्मणेन स्वयमत भरतेनापि शत्रुघ्ननाम्नां कोदण्डी कौशिकस्य कृतवरम् अभितुं लक्ष्मणेनायनो यातः यातो भूताता वाच मुनिगतितमनुः त्वन्तसान्त्वात्वकेतः नृणानां त्राणाय बाणैः मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मात् अस्त्रजालं मुनिवनमगमो देवसित्या सिद्धास्त्रमाख्यं मारीचं द्रावयित्वा मगशिरसि सरैः अन्यरक्षांसि निघ्नन् कल्यां कुर्वन् हल्यां पतिपतरजसा प्राप्य वैदेहकेहं बिन्दानश्चान्त्रचूटं तनुः अवनिसुताम् इन्दिरामेव लब्ध्वा राज्यं प्रतिष्ठातस्त्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः आरुन्दाने रुषान्ते भृगुकुलतिलके सङ्क्रमय्य स्वतेजो याते यातोऽस्योऽध्यायां सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनागतातो गतवति भरदे माधुरास्यादिवसं ताताराप्याप्तोऽभिषेक तव किल विहित केकयातीशपुत्र्यां तादोक्त्या यातु कामो वनमनुजवतु संयुतश्चापतारः पौनारारोद्य मार्गे गुहनिलयकत त्वं जटाशीरतारी नावासन्तीर्त्य गङ्गाम् अतिपतवि पुनस्त्वं भरद्वाजरमासमारात् नत्वा तत्त्वाख्यहेतोः अतिसुखमवसः चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिकिन्नं खलु भरतमुखात् स्वर्गयातां स्वदातां तप्तो तत्त्वाम्बु तस्मै निततितभरते पादुकां मेदिनीं च अत्रिं नत्वा तकत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुखदिमकलयः चारुभो सारभङ्गीं नत्वागस्त्यां समस्ता सरनिकर सभद्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषीः ततनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि तत्ते पतिपितृ सुकृतं वीक्ष्य भूयो जटायुं मोदात् कोता तटान्ते परिरमसि पुरा पञ्चवड्यां वतुढ्यां प्राप्त्याः शूर्पणख्या मदनजलधृते अर्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतम वृषातेन निर्लूननासां दृष्ट्वैनां वृत्तचिष्टं करमभिततं दूषणं च त्रिमूर्तं व्याहिंसी रासनानभ्ययत समतिकान् तक्षणात् अक्षतोष्मां सोदर्या प्रोक्तवार्ता विवस दशमुखातिष्ठमाया मारीचमाया सारङ्गं सारसाक्ष्या सबृहितम् अनुगत प्रावधीर्बाणकातं तन्मायाक्रान्त निर्याभित भवदनुजां रावणस्तामकार्षीत् तेनार्तयभिः। त्वमन्त किमपि मुदमताः तत्त्वबोधाय लाभात् भूयस्तन्वीं विचिन्वन् अहृतदशमुख त्वत्त्वतु मत्वतेनेति उक्त्वा यादे जटायौ दिवमत सुहृतः प्रातनो प्रेतकार्यं कृष्णानां तं कबन्धं जगत्नितशबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वादसूनुं भृशमुनिमतमनाः पाहि वातालयेश। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।